अग्निविदतमन्तरा ब्रह्मतेन पुनीमहे भाभ्यां देवसवितः पवित्रेण सवेन चायतं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागा आदयस्ते पुष्पेस्तन्वो पितृष्ठाः दया वदन्तस्सधमाद्येषु वयग्स्यामतयोरहीणां वैश्वानरो रश्मिभिर्मापुनातोपात प्राणेने शिरोपयो भूः ज्यावा पृथ्वीपै सापयोभिः ऋतावतीज्ञे महापुनीतां बृहद्भिः सवितस्तुभिः वरजिष्ठैर्देवमन्वभिः अग्नेदक्षैः पुनः हिमायन देवा पुनतायनापो दिव्यङ्गितः तेन दिव्येन ब्रह्मणायदं ब्रह्म पुनीमहे पावमानीरध्येति ऋषिभिः सम्भृतगण्डसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमाने स्वस्त्यैनेहितगाहिपय स्वतीहृभिः सम्भृतोरतः ब्राह्मणे प्रमृतकं हितं पावमाने तिसन्तनः मल्लोकमधो अङ्कामान् समर्थयन्तनः देवैर्देवैः समावृताः पावमाने स्वस्त्यैनेहितगाहिकृतश्चिदहरणभिः सम्भृतोरतः ब्राह्मणे प्रमृतकं हितं तेन देवा पवित्रेण आत्मानं प्रतेजतः तेन सहस्रधारेण पावमान्यप्रन्तमा प्राजापत्यं पवित्रं ततोऽद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नीति सहमावरातो सोम स्वस्त्यावरुणस्तमेध्या यमो राजा प्रवणाभिपुनातमा जातवेदा मूर्जन् च पुनातो भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं दिग्जाय गातुं दिग्जपते देवी स्वस्तिरस्त्रः ऊर्ध्वं जगाद्भेटिजं तन्नोस्तद्विपते सञ्चतुष्पते ओं शान्तिः शान्तिः शान्तिः।
भवन्मारिः ॐ स्वानमग्न आवाहयातधान् किमेदनं संहिते एव वन्दितो हन्तारस्योर्भूविधाम् आद्यस्य परमे स्थिञ्जाता वेदस्तनो ओमसन् अग्ने एतोलस्य प्राजानया तथा धान्विलापयाम् विलापन्तु या तथा न अत्रिणो ये भेदनाः अथेतमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निपूर्व आराभतां प्रेन्द्रो नदतु बाहुमान् ब्रवीत सर्वो जातमानयमस्मेत्येत्यां तस्यामदे वीर्यं जातवेद प्रणो ब्रूहि यातधानान्दचक्षः तुजा सर्वे परे तप्ताः परस्तात्त आयन्त प्रब्रुवाणावपेदम् आराभस्तु जातवेदोऽस्माकार्धाय जज्ञते दूतो नो अग्ने भूत्वा यातधानान् विलापयाम् तमग्नेया तथा नानपाबद्ध्वा विहावाः अथ ईशामिन्द्रो वज्रेणापि शेरषाणि वृश्यतु इदं समितिया तथा नान्नदे भेडा विवावाहत् एदं श्रीमानकार्यहस्तस्तवताञ्जनाः अयं स्तोभान आगामदिवं स्वप्रतिहर्यतां बृहस्पतेवते लब्ध्वाग्ने एषो भाविविध्यतं या तथा न सजोपजः प्रजान्नयस्वजां यस्तो भानस्यापाता या परामक्षतावारम् यत्र एषामग्ने जनेमानवेद्धगः आदतामत्रिणां जातवेदः तां सम्ब्रह्माणावावृधानो जच्चे एषां तदतरहामग्नेम् अस्मिन् वसवसावोधारयन्तीन्द्रपूषावरूढो मित्रोऽग्निः इममा आदित्यावत विश्वे च देवावतारज्योतिः च धारयन्तु अस्य ते एवाप्रयसज्योतिरस्सौर्यो अग्निर्तबाहिरण्यं सपत्ना अस्मद्धारे भवन्तु तमन्नाकमधीरोह एवम् यं देवानामसोर्भो विराजितवसाहि सत्यावरूढस्य राज्ञाः तदस्परिब्रह्माणा चाचादान उग्रस्यामण्डोरजमन्नायामि नमस्ते राजं नरुणास्तु मण्यवे विश्वं शिग्रणिचिकेटी दृग्धं सहस्रामण्यान्वतो वामसागं सुतंसि एवाति शरदस्तभाजं यदवक्थान्वतन्यपया आवर्जनं बहु राज्ञस्त्वा सत्यधर्मणो मुञ्जा विवरोणादहं मुञ्जावित्वा वैश्वानरादर्णवान्माहतस्परिं सुजातानग्रेहावाद ब्रह्मचापाचिकीहनः वषट्ते पोषण्यस्मिन् सूता आवरिजमा होता आकृणोत वेधाः विश्रातां नार्युतप्राजाता विपर्वाणजहतां सोतवा ॐ चस्रोदिवप्रशस्रो भूम्या उतां देवागर्भं समैरजन्तं यो नवन्तु सूताभे सोषाव्योर्णोतु वियोनं हापयामसि श्रद्धया शोषणे त्वमवत्तं विष्कले सुजां नेवा मां तेन पीवासनेवामज्जस्वाहातम् अवे एतवृष्णसेवाल्लं सुने जराय्यवत्तवेवा जरायोपज्यताम् उते एभिरद्मेहानं वियोनिं विगवीनीकीं विमातरञ्च पुत्रञ्च विकोभारञ्जरायुणा वा जरायोपज्यताम् यथा वातो यथा वनो यथा पतन्ति पक्षिणाः नेवात्मन्दासमाससागञ्जरायूणा पता वा जरायोपज्यताम् यथा वातो यथा वनो यथा पतन्ति पक्षिणाः एवात्मन्दासमाससागञ्जरायूणा पता वा जरायोपज्यताम् जरायुज प्रथम श्रेयोरुषापातभ्रजास्तनेन्नेतवृष्ट्यां स न अमृणाद तन्वारजुगोरजन्ये कमोजस्त्रेधाबीजक्रमे अङ्गे अङ्गे द्वजटा आशिश्रियारण्णामस्यन्तस्त्वा हविषा आपिथ्येम अङ्गान् सामङ्गान् हविषा आविधेम योऽग्राभीत्पर्वा आस्याग्रभीत शक्त्यावतघासये नम्बरस्पररा विवेशायोऽस्यां यो प्रजावा आतजाय चतुष्पवनस्पति इंद्रतां पर्वातांश्चां सम्मे परस्मै गात्र आय समस्तवाराजमें सम्मे एतर्भ्यो अङ्गेभ्यः समस्तु तन्वे हेममां नमस्ते अस्तु जिते नमस्ते स्तन इत्नवे नमस्ते अस्तस्मान् येन आदूढासे अस्यासि नमस्ते प्रवतो न पाचितस्तपस्तमोहासि प्रणया आनस्तनोभ्यो मयस्तोकेभ्यस्तुधि प्रभातो न पान्नमा एवास्तुभ्यन्नमस्ते हेतेतपोषे कृण्मः विद्मते धामा परमङ्गुहा यत्सामन्त्रे अन्तर्निहेता जनाभिः यान्त्वा देवासु जन्तविस्तुषं कृण्भानासानाय दृष्टं सा नो मृडविदधे गृह्णानादस्य एते नमो अस्तु देवीं भगावस्यावर्च आदिश्यधि वृक्षादि वस्त्रजं महाबुद्ध इव पर्वातोच्चविश्वा आस्ताम् एतादे राजन् कन्या वधूर्नधूयतां जम सा मातर्पच्छतां गृहेद्धो भ्रातरधो पितुः एतादे एकलपारा आजन्तामो ते परिदुद्मसि जोक्परिष्वा आसाता आसेवस्तमोऽप्यात् असीतस्य ते ब्रह्माणः कस्यपस्तगयस्य जाम् अन्तःकोशमेव जामयोऽपि रक्षामि ते भगं संस्रावन्तु सन्धावस्संवाताः सम्पादत्रिणाः
इमं यज्ञं प्रतिभो मेषन्तां संश्राव्येन हविषा जुहोमि यहैव हवमायाद्वहसं श्रावणावतेमं वर्धेदागिरः यहेत सर्वोज पशुरस्मिन् तिष्ठतयारयिः येन दीनां संस्रवञ्जुत्सा आसत्सदमक्षीताः तेभिर्वेतर्वैः संश्रावेर्धनं संश्रावयामसि ये सर्पशः संस्रवन्ति क्षीरस्य चोदकस्य च तेभिर्वेतर्वैः संश्रावेर्धनं संश्रावयामसि ये एमाभास्याहं रात्रिमधुस्थराजमत्रिणाः अग्निस्त्रीयो जातः अस्मभ्यमधिब्रवत् सीताजाध्याः वरोणस्तीजायाग्निरुपावति सीतं इन्द्रप्रायच्छत्तदङ्गजातचातानम् इदं विष्कन्धं तहत इदं बाधते अत्रिणाः अनेन विश्वाहेया जातानि विसात्स्याः यदि लोकां यज्ञस्तुन्यति पूरुषं तन्त्वासीन विद्यामो यथा नो सो अवीरः अमोनिशायन्ति योषितो हिरालोहितमासतः अभ्रातारेव जामेस्तिष्ठन्तः तवर्तितः अधिष्ठामध्यमे कनिष्ठिका चदिष्ठा जिद्धमनिर्महि तदस्याधमनीनां सहस्रहिराणाम् स्त्रिन्मध्यमा इमा साकमन्तारं सतां परेवस्सिका तावते धनोर्बृहत्यक्रमे निष्ठा तेलया तातुकं निर्लक्ष्मल्लां या निररातिं सुवामसि अथया भद्रातानेन प्रजाया अरादन्नयामसि निरराणं वेदादापदो निरहस्ता जोर्वरोढ मित्रो अर्यमां निरस्मभ्यमनोमतीरराढा प्रेमान् देवादाविडसौभागाय यत्ता आत्मनि तन्वां घोरमस्ति यद्वाके च प्रचक्षाणेव सर्वं तद्वाचापाहन्मो वैन्देवस्वासुवितादूदयत् दृश्यापतिं मृषादिं गोषेधां विधमावतां विलेढ्यं ललां यान्तास्मन्ना आसयामसि मानो विजन्मव्याधिनाः ॐ धीति वाजे नाजन् भजो ग्रह्मणास भाजे वादनृतानि त्रिजेन ब्रह्माणामावृधाना त्रिजेनामन्वतनामाधेनोः सवेद पुत्रपितरं च मातरं ततो निर्भूवत्स भूवत्पुनर्मघः सद्यामो ओरुणोऽन्तरिक्षं स्वाहा स इदं विश्वामभवत्स आभावत् अथर्वाणं पितरं देवबन्धुं मातृगर्भं पुत्रसञ्जुबालं यें दिग्जम्बनादाजगेत प्रणो वोच्छस्तमिहेह ब्रावः अयाविष्ठाजनयन्कर्वाराणि हि घृणीरुर्वराय गातुः स प्रच्युतैद्धरणं मध्वो अग्रं स्वया तन्वा तन्वा मैरयिताम् एकाय च दशविश्चाजुहते द्वाभ्यामिष्टये एवं सत्याच्चां चतुर्विश्च वहासे त्रिंशता च वियुग्भिर्वाजिहता विमुञ्चां यज्ञेन यज्ञमहेन्द्रदेवास्तानि धर्माणि प्रथमान्य आसन् ते हनागं महिमानस्यन्ताम् यत्र पूर्वे साध्याः सन्ति देवाः यज्ञो बाभूवस आबाभूवस प्रतिज्ञे सबो वावृधे पुनः देवानधिपतिर्बभूवसो अस्मासु द्रवीण मादाधातु यद्देवा देवान् हविषाय जन्तामर्त्यान् मनसामर्त्येनां मदे एव तत्रापरमे यो वन्पस्य एव तददितो सूर्यस्यां यत्पुरुषेण हविषा यज्ञं देवातन्पदाम् आस्तेन तस्मादो यो यद्विहव्येने जरे मुग्धा देवा उतसनायाजन तोतगोरंग मुग्धा देवा उतसनायाजन मुग्धा देवा उतसनायाजन तोतगोरंगे पुरुधायाजन यें दिग्जमनादाजगेत प्रणो अवोच्छस्तमिहेह ब्रावः अदितर्जोरतीतरन्तरिक्षमतीतर्माता स पिता स पुत्रः विश्वे देवादीति पञ्चजनादीतर्जातमदीतर्जनित्वं महेमोषमातरं सुव्रतानां तस्य पत्नीं वासे हवामहे सुविक्षत्रामचरं तीं रोचीं सुधर्माणमदीतिं सुप्रणीतिं दैवीं नामं दरिद्रामणागस्रावन्ती मारोहे मां स्वस्तये वाचस्वनप्रासवे मातरं महेमदीतिर्नाम वचासा करामहे यस्या उपस्था उर्वा अन्तरिक्षं तानस्सर्मद्रवरोधं नियच्छात् ते पुत्राणामतीतेरकारशमवा देवानां बृहतामा नर्मणां तेषां हि धामागविषक्तामुद्रियं नयनान्नमासां परो अस्ति कश्चन
भद्राधिश्रेयप्रेह बृहस्पतिप्र एताते अस्तु अथेवमस्यावर आपृथिव्या आरे त्रिङ्गुणेः सर्वावीरं प्रपाथे पधामाजनिष्ठभूता प्रपाथे दिवप्रपाथे पृथिव्याः उभे अभिप्रेतामे स्थे आचपरा आचरति प्रजानन् पूजे मा आचा अनुवेदर्भास्तो अस्माम् अभायतमे रणेषु स्वस्तिदा आग्रो निस्तर्वा वीरो प्रायच्छन् प्रजयेत् प्रजानन् पूषन्तव ओरते वयन्नरिष्येम कदाचन स्तोतारस्ते अस्मादि परे पूषा परस्ताद्धस्तं दधात दक्षिणं पुनरेणानष्टमाजातसन्नस्तेन गमेमहिं यस्ते तानस्य सयुर्यो माजो भूर्यस्तुं नयस्तहवो यस्सुदत्राः येन विश्वा पुष्यासि वार्याणि सरस्वती तमेह धाता वेगः यस्ते पृथुस्थान इत्नुर्यरुष्टो देवक्येतुर्विश्वा मा भूषातीदं मानो अवधिर्विद्युता देवसस्यमोतवाधीरत्मिभिः सूर्यश्च सभाजामासमेतिश्चावतां प्रजापातैर्दिहितरौ संविधाने येन असङ्गच्छा उपामाक्षाच्चारो वदाने पितरः सङ्गातेषु विद्मते एतभेनामानरिष्ठानामवासि एते के च सभासदस्ते मे सन्तु सभासदः एतामहं समासे एनानां वर्चो विज्ञानमादादे अस्याः सर्वस्याः संसदो मामिन्द्र भगिनं कृणं यद्वमनपरागतं यद्बाद्धमिह वेहवान् तद्व आवर्तयामसि मयि पौरवतां मनाः दासोर्यो नक्षत्राणां जंस्तेजां स्यादते एवास्त्रीणां च पुंसां च धृतां वर्चा आदादे अभिक्तं देवं च वितारामोञ्जो कविक्रातुम् अर्चामि सच्चसावं रत्नधामभिप्रियं मतिम् ऊर्ध्वाय स्यामतिर्भा अजुज्युत्सवे मनिं सा वीर्हिते एव प्रथमाजा पित्रे वर्ष्माणामस्मै वरिमाणामस्मै अथास्मभ्यं च विदर्भार्याणि दिवोदीव आसु वा भूरि पस्वः नमो ऊना देवस्तावरेण्यो दधद्दं दक्षं पितृभ्य आयुंषे विवात्सवं मम दादेन मिष्टे वृज्माचित्रमते अस्य धर्माणि तां सा विदस्तच्चसा वंसचित्रामाहं रोणे समदं विस्तवाराम् यामस्कण्वदो गण्पवीनां सहस्राधारां महितो भगाजं बृहस्पते सवेतरवर्धये एरं ज्योतये एरं महतेजो भागाजं संसीतं चित्सन्तरं तं चार्थी विश्वा एनमनो वदन्तु देवाः धाता दाधानो रयिमीजा नो जगादस्पतेः तरपूर्णेन यच्छतु धाता दाधादे प्राचीन देवातमक्षेतु वयं देवस्याधेमयमतिं विश्वराधतः धाता विश्वावार्या दधातु प्रजागामाय धातुटे एतरोणे तस्मै देवा अमृतं संजायन्तु विश्वे देवा अदेजस्तोषाः धाता राजस्सा वितेन्दूषन्तां प्रजापातर्निधिपातर्णो अग्निः तस्या विष्णुप्रजया सम्राणो यजमानाय द्रवीणं दधातु प्रणावस्तपृथिवीभिन्धि दिव्यन्नभाः उद्रादिव्यस्या नो धातरेजा नो विश्याद्रं नग्नं नस्ताता ब्रह्मोजाघन प्रणापतां पृथिवी तीरदानः आपश्य तस्मै कृतभिक्षारन्ति यत्र शोभस्तदमित्तत्र भद्रं प्रजापातर्जनेति प्रजा इमा धाता दातसमनस्य मानः सञ्जानाना सम्मानसस्यो ओरयो मयि पुष्टं पुष्टपतिर्दधातु अन्वाद्यनो नो मदर्यज्ञं देवेषु मन्यताम् अग्निष्टाहव्यवाह नो भवातान् धातुटे मम अन्विदानुमते त्वं वंसासे सञ्चानस्कृतिं निरस्त्वा हव्यमाहूतं प्रजां देवी रदास्वरः अनोमन्यतामनुमन्यमान प्रजा अनोमन्यतामनुमन्यमानः प्रजावन्तन्नयमक्षयीयमानं तस्या वयं हेडासि मापि भूमिसुमृढीके अत्मतोस्यामाम् यत्तेनामासहवं सुप्रणेतेनोमते अनुमतं सुदानु तेन आनो यज्ञं पीवृष्टवारैरयिन्नो देशभगे सुवीरम् एवं यज्ञमनोमन्त्रजगां सुक्षेत्रतायै सुवीरतायै सुजातं भद्राख्यस्या प्रमातर्बभुवस्यं यज्ञमावतु देवगोपाम् अनुमति सर्वामिदं बाभूव यत्तिष्ठा जराधीदो च विश्वमे जाति तस्या आस्तेव सुपदोस्यानुमते अनुहिमं जातेनः समेत विश्वेव च सापतिं द्वजेको विभूरति धर्जनानां सपूर्व्यरोतानमविवाह सत्तं वर्त निरणो भावृतजेकमित्पुरु अयं सहस्रमानो दुरेका वीनां मदर्ज्योतिर्विधर्मणि भ्रद्रः समेति ऋणुदस्समैरयन् अरेव सस्ते सहस्वसाय मञ्जुमत्तामाश्चिदेगोः
दौष्यप्रेन्दोर्जे वित्तन्दक्ष अभ्युवामराज्याः दुर्नाम्ने सर्व दुर्वादस्तास्मन्नाशयामसि यन्न इन्द्रोघ्राणदिदग्निर्विश्वे देवामरुतो यत्स्वर्गाः तदस्मभ्यं सविता सत्यधर्मा प्रजापादरणो मदन्येच्छात् यो वीर्यैर्विरतामसविष्ठात् यो पत्ये एते अप्रादेतोभिर्विष्णोमकन्वरोणं पूर्वभूतिः विष्णोन्नकं प्रावोचं वीर्याणि यप्पार्थिवानो मेरजांसि यो अस्का भायदुत्तारं सस्थं विचक्रमाणस्त्रेधोरु गाजः प्रतद्विष्णुस्तवते वीर्याणि मृगोन भीमकुचरोगिरिष्ठाः यस्योरषित्रविक्रमाणे प्रदक्षियन्ति भुवानान् विश्वात् गुरुविष्णो विक्रामस्थो रक्षयायनस्कृतिं कृतं घृतयोनेऽपि प्रप्रायज्ञपातन्तिरम् इदं विष्णुर्विचक्रमे त्रेधा निदादे पदा समूढमस्य पां सुरे त्रीणि पदा विचक्रमे विष्णुगोपादाभ्यः इतो धर्माणि धारयन् विष्णोकर्माणि पश्यतो अभृतानि पस्पसे इन्द्रस्तेजस्तखा तद्विष्णो परमं पदं तदा पश्यन्ति सूर्याः दिवे विचक्षुरातातं दिवो विष्णु उत पृथिव्या महो विष्णु उरोरन्तरिक्षात् अस्तो प्रणस्य बहुभिर्वसव्यैराप्रेच्छ दक्षिण अदोत सव्यात् इडेवास्माव अनोवस्तां मृतेन इत्यापदे प्रणते एते भजन्ताः घृतपादे जक्वार इजोमा पृष्ठोपा यज्ञमस्तवै स्वदेवीं वेदस्वस्त्रिर्द्रुघण स्वस्ति पारसुर्वेद परसुर्न स्वस्ति अविष्कृतो यज्ञमास्ते देवासो यज्ञमञ्जुरन्दाम् अग्ना विष्णुमहिधाम प्रियं वां विधो कृतस्य गुच्चस्य नाम दमे एदमे सप्तरत्नाधानोपदेवान् जप्पा कृतमाचारण्यात् अग्ना विष्णुमहिधाम प्रियं वां विधो कृतस्य गुच्चादृषाणौ दमे एदमे तृत्यावावृधानोपदेवान् जप्पा दमे एदमे तृत्यावावृधानोपदेवान् जप्पा कृतमुच्चारण्यात् स्वाक्तं मेद्यावां द्वे स्वाक्तं सविताकारतं स्वाक्तं मे ब्रह्माण स्वाक्तं सविताकारदम् इन्द्रोतिभिर्बहुलाभिर्णाद्यजावत्श्रेष्ठाभिर्मघवंशोरजिन्वां यो नोद्वैतदारस्तस्पादे श्रीमद्विष्णुस्तो प्राणो जाहात् उपप्रियं पणिप्रतं जवानमाहुते वृथम् अगन्मबिभ्रातो नमो दीर्घमायु कृणोतु मे सम्मा आसञ्जन्द बृहदस्सम्भूतासं बृहस्पतिः सम्मायमग्निसञ्जतु प्रजया च धनेन दीर्घमायु कृणोतु मे अग्ने जातान् प्रणोदामे सपत्नान् प्रत्यजातान् जातवेदोर्दस्वाम् इदं राष्ट्रं विपरीतो भगाय विश्वा धस्पग्ने जातान् प्रणोदामे सपत्नान् प्रत्यजातान् जातवेदोर्दस्वाम् अथ स्पदं क्रोणस्वाम् ये प्रोतञ्जवो नागसस्ते वजमदेतये स्याम प्राण्यान् सपत्नान्तः सहस्रप्रत्यजातान् जातवेदोर्दस्व इदं राष्ट्रं विपरीतो भगाय विश्वा नमनो मदन्तु देवाः इमायास्ते सहस्रं धमनीरुतं तादान्ते सर्वासामहमस्मानाभिलमप्यात्थां परञ्जो निरवरन्ते कृणोमि मात्वा प्रजाभिभून्मोदसूनुः अप्स्वाहात्वा प्रासङ्गृणोमि स्मारन्ते अपिधानन्ते कृणोमि अक्षयो नवदूतङ्गासो अनेकन्नो समञ्जानम् अन्धक्रोणिष्ठमां इन्नो सहासाति अभित्वा मनोजाते न दधामि मम वासासां यथा सोमकेवालो नान्यसङ्कीर्तयाश्चराम् इदं खानामिभेदजं मां पश्यमाभिरोरुदं प्रायतो निवर्तानमायतप्रादनन्दानं येनानि चक्र आसुरेन्द्रं देवेभ्यस्परे तेनानि गर्वे यथात्वामं दधाते दानि सुप्रेया प्रतीति सोमावति प्रतीक्षितशौर्यं प्रतीति विश्वान् देवान् तान् पाच्छावादामति अहं वादामि ने त्वं सभाजामहत्वं वद ममेदस्तङ्गेवालोनान्यासां कीर्तयाश्चन इदं खानामिभेदजं पश्यमाभिरोरदं परायतो निवर्तानमायतनपादनन्दानं येनानि चक्रासुरेन्द्रं देवेभ्यस्परे तेनानि यथात्वामं दधाते दानि सुप्रीया प्रतीति सोमावति प्रतीक्षितशौर्यं प्रतीति विश्वान् देवान् तान् पाच्छावादामति
अहं वादामि ने त्वं तभाजामः त्वं वदाम ममेधस्तङ्गे बालो नान्यसङ्कीर्तजाश्चन इति वासेतिरोजन्मदेवा नाद्या स्थिरः इयं हमक्षन्त्वामोटादिर्बद्धे वन्यानायतु दिव्यं तो पर्णम्बाय संबृहन्तापाङ्गर्भं वृषभमोटाथीनाम् अभिपतो रुच्यादर्पयन्तमानो गोष्ठेरायस्थां स्थापयाति यस्य व्रतं सर्वे यस्य व्रतोपतिष्ठन्तापाः यस्य व्रते पुष्टपतिन्विष्टस्तं सरस्वन्ते ममासे हवामहे आ प्रत्यञ्जं दासरे दास्तुं दरस्तुन्दं स्तवदन्नयस्थां कायस्फोटं तवस्सिंहसानां यह भूमे मसदानन्दहीनाम् अतिधन्वान्नित्यपस्तादस्येनोर्दक्षा अवसानदर्शः तरन् विश्वाण्यवार्यान्सेन्द्रेण शिक्षा शिव आजागम्याते सेनोर्दक्षा दिव्यस्व पर्णसहस्रापात् शतयो निर्वयोधाः सनोनेच्छात्वसेत्परावृतमस्माकामस्तु पिदोषस्वधावात् सोमारुद्रायमेधान्यस्मद्विश्वातनूरूभेरजाने दत्तं बाधेदां सोमारुद्रावृतं विटोचे मे भयानो गयामा विवेचा गयामा विवेचं बाधेदां दूरं निरोधं पराजे संजनेन प्रभुमुक्तमस्मत् सोमारुद्रायमेधान्यस्मद्विश्वा तनूरूभेरजाने दत्तम् अवश्यदं मञ्जितं यन्नो असत्तनूरूपत्तं कृतमेनो अस्मद् शिवास्त एका अशिवास्त एका सर्वा बिभ्रटे सुमनस्य मानः तिस्रवाचोरहेदान्तरस्मिन्दासामे काव्यवा पातानुघोषम् उभाजिज्ञधुर्नपराजेत्थेन पराजिज्ञकतरश्च नैनायोः इन्द्रस्तवृष्टो यदपत्प्रदेधां त्रेधा सहस्रं विदते एरयेत्थां जनाद्विश्वजनेन आच्छिन्दतस्पर्याभूतं दूरात्वामन्योद्धृतमीर्ष्यायामाभेदजं दूरात्वामन्योद्धृतमीर्ष्यायानामाभेदजम् अग्नेरेवाचदहतो दावसदहत पृथक् एतामेतस्यैर्ष्या मुद्राग्निमेव समयां सिरे एवानिप्रतिष्ठिकेजा देवानां सस्वसा जुरस्वा हव्यमाहुतं प्रजान् देवीम् दिदिर्धिनः यासो बाहुस्वङ्गरस्सुषमाबहुसुवारि तस्ये विस्पत्ने विस्येने बाल्यजोहतनां या विस्पत्ने नवसि प्रदेशे सहस्रस्गाभियन्ते देवीं विष्णो आपतदुभ्युं दातः विपदन्ते विराधा सेजोदेस्वाम् ॐ देवीं दुर्गं विद्मनापादमस्मन्निग्ने स्वहवा जोहवेमि सा नो विश्ववारण्यच्छात् नियच्छात् ददातु वीरं सदाय मुख्यं ऊर्देवानामृतसपत्ने हव्यानोश्च हविषोजषेतां शृणोतु यज्ञमोषतेनो जरायस्फोटञ्च गदुरे दधातु राकामहं सह वाजुषदेहो वै शृणोतु रसभगाबोधात् उत्पन्नां सेव्यत्वसूच्याच्छिद्यमान या ददातु वीरं सदाय मुख्यं सोमारुद्रावमेतान् विस्मद्विश्वातनोषो भेषजाने दत्तम् अवश्यतं मुञ्जितं जन्नो असत्तनोषो बद्धं कृतमेनो अस्मदे शिवास्त एका सेवास्त एका सर्वा विवृणुमनस्य मानः तिस्रोवाचो निहितान्तरस्मिन्दासामे काव्यपापातानुघोषम् उभाजिज्ञधुर्नपराजेत्थेन पराजिज्ञेकतरस्य नैनायोः जनाद्विश्वजनेन आच्छिन्दतस्पर्याभूतं दूरात्वामन्योद्धृतमीर्ष्यायां नामाभेषजं दूरात्वामन्योद्धृतमीर्ष्याया नामाभेषजं यासु बाहुस्वङ्गरस्सुषोमाम् अग्नेरेवासदहातो दावसदः तप्रथाक एतामेतस्यैर्ष्या मुद्राग्निमेव समया शनि एवालिप्रतिष्ठिकेया देवानां स्वसा हव्यमाहुतं प्रजान् देवी दिदिर्धिनः यासो बाहुस्वङ्गरस्सुषोमाबहुसुवारे तस्य विस्पत्ने नमसि प्रदेशे सहस्रस्तकाभ्यन्ते देवीं विष्णोपद्भ्यं राताः विण्डपतिं देवी राधासेचोस्वाम् ॐ देवीं दुर्गं विद्मनापादमस्मन्यज्ञतः वाजोहवेमि शृणोतु यज्ञमोषतेनो जरायस्फोटञ्च गदुरे दधातु राकामहं सह वाजुष्ठितिहो मे ॐ देवीं दुर्गं विद्मनापादमस्मन्यज्ञे
सुहवाजोहवीमि सानो रयिं विश्ववारण्येच्छाददातु वीरं शतदाय मुख्यं कुहुर्देवानामृतस्य पत्नी हव्यानोऽस्य हविषो ओजुषेतां शृणोतु यज्ञमुषतेनोजरायत्पोषं च कुदुषे दधातु राकामहं सहवासिष्ठिते हुवे शृणोतु न सुभगा बोधातुत्मना सेव्यत्तपस्सूच्याच्छिद्यमानया ददातु वीरं सददाय मुख्यं यास्ते रागेतु मदे सुबेदासोजाभिर्ददासि दातुरेव सोनि ताभिर्णाच समना उपागाहे सहस्राभूषं सौभाग्ये రణాణాం దేవానాం పత్ని ఉషతేరావందన ప్రావందన సదేవాజ సదే యా పార్థివాసు యా అపామపి ఉవ్రతే తానో దేవే సహవాశర్మా యచ్చంతు ఉతజ్ఞావ్యంతు దేవపత్రేంద్రాణ్యాజ్ఞాయస్సునిరాట్ ఆరోదాసి వరుణాని శృణోతువ్యంతు దేవేర్య ऋतर्जनेनां यथाक्षमसनविस्वाहन्त्य प्रति एवाह मध्यके तवानक्षैर्मज्जातमपदे दुराणामदूराणां विजामवद्युतीनां समेतो विशदो भगो अन्तरहस्तं कृतं मम ईडे अग्निं त्वावसन्नमोऽभि देहप्रासक्तो विचारकृतन्नाः तथेर्वप्रभारे वादयद्विपदक्षिणं मरुतां स्तोमामृध्यां वयं जाये मत्वजायजावृतामस्माकं समुदा भरे भरेम् अस्मभ्यामिन्द्रवरे यस्तुगङ्ग्रोधिप्रशत्रूणां मघवन् वृष्ट्यारजाम् अजये सन्तासल्लेखितमजये सम्पथम् अविम्रको यथा देवामध्रामिते कृतम् उत प्रहामते देवाजयति कृतमेव स्तग्धीमिति नोति काले यो देवकामो न धनं रणद्धिसमित्तनाय सृजते स्वधाभिः गोभिष्टरेममन्द्रेवं दिवे नमः क्षुधं बृहूत विश्वे व्यन्दाया सुप्रधमाधनान्निरिष्टासो वृजनेभिर्जयेम कृतं मे दक्षिणे हस्ते जयो मे सव्य आहितः गोजिद्भूयासमस्वजिद्धानं जयो हिरण्यजित् अक्षाफलावते द्युवं दत्तकाङ्क्षीरणीमिमां सम्माकृतस्य धाराज धनुष्णावणे एव नश्चित बृहस्पतेन परिपातपश्चादतोत्तरस्मा दधारादघायोः इन्द्रपुरस्तादुतमध्यतो न सकातकेभ्यो वरीयः कृणोतु संज्ञानन्नस्वेभिः पुनरातावेदाम् अग्निष्टदाहान्निरुडोदेरपस्थात् तदात्मन् पुनरावेशयामि ते मेमं प्राणोः आसेन्मो आपानो वहाय परागात् सप्तर्षिभ्यः एनं परिददामि तजे एनं स्वस्तितरसे एव हन्तु प्रवेशितं प्राणापानावनड्वाः विवव्रजं व्याहान्येन्दमृत्यवजनाहुरिताराञ्छदं ये वस्तुं प्राणापानो मापाघातमितो जीवं शरीरमस्याङ्गानि जलसे एव हतं पुनः जराये त्वा परेदामि जराये निधूमामि त्वा अमुत्रभूजादधियद्यमस्य बृहस्पतेरभिजस्तेरवञ्चः प्रत्योहता मृत्युमस्मद्देवानामग्ने पिठजासते एभिः संक्रामतं मजाहेतं तरेरं प्राणापानोते सैजा विहस्ता सदन्ते एव सर्वतो वर्धमानोऽग्निष्टे गोपाधिपावसिष्ठः आयुर्यत्ते अतेहितं पराचैरापानप्राणः पुनरातावेदाम् अग्निष्ठदाः निर्णोतेर्पस्थात् तदात्मन्पुनरावेशयामि ते
मेवं प्राणो आसीन्मो अपानो वहाय परागात् सप्तर्षिभ्य एनं प्रेदामितजे एनं स्वस्ति जनसे वहन्तु प्रवेदं प्राणापानावनड्वाः आविवव्रजम् अयं जारिं नस्य बाधिररिष्ट यः वर्धताम् आते प्राणो सुवामते आयुर्णो विश्वतो दाधादयमग्निर्वरेण्यः उद्वयं तमास्फुरिणो हन्तो नाकामुत्तमम् देवन्दे वत्राजोर्यमगन्मज्योतिरोत्तमम् अतन्त्रामायजामहे याभ्यां कर्माणि कृण्वते एते सदा राजतो यज्ञदेवेषु यच्छतः ते बाह्वोर्बलामस्तनशीर्षेणोतमध्यतः अध किं पापयामया उच्छे बिभर्ष्यर्भकम् अदन्तित्वा पिपीलिका विरुष्यन्दिमयोर्याः सर्वे फलप्रवाधसार्को ओटमनसं विषं य उभाभ्यां प्रहराजपुच्छेन चास्येन चाम् आस्ये हेरते विजिङ्गोते पुच्छधावासत् यदा तदावदातो मे विचक्षुवेद्या च मानसचरातो जनाङ्गनो यदात्मनि तन्वो मे विरिष्टं सरस्वती तदा प्रोणद्धृतेन सप्तक्षारन्ता वे मरुत्वादे पित्रे पुत्रासु अप्याविवृतं हृदानीम् उभयेतस्योभे अस्य रात उभे जाते ते उभे अस्य पुष्यतः इन्द्र आवृणादुतपाविं सुतं सोमं प्रभृतं मद्यं तृतव्रतो युवो रथो ध्वरो देववे एतजे प्रतिस्वसारमपायातु पीतये तिरश्चराजेन हृतात्प्रदाको परिसम्भृतं तत्कङ्कपरवणों विरुदानिषत् इयं वीरन्मधो जाता मधुनात्मखनात्मन्यं वीरन्मधो जाता मधुश्चन्माधुला मधुः साविरजस्य भेदजितो मजगजम्भ्राणि ततो दष्टं ततो धीतन्तस्तेन प्रजामसि अर्भस्यात्र प्रदंसिनो मजगस्यारसं विषं य उभायं जो वक्राविपारव्यं गोविकानि वक्रावृजना कृणोति तानि त्वं ब्रह्मणस्पत इषिकामिव सन्नामः हरसस्य सर्कोटस्य नीचेन स्योपसर्पातः विषं ह्यादिश्यधो येन मजीजवं ते बाह्वोर्बलामसरसेरटेनोतमध्यतः अथ किं पापयामया उच्छे भर्जर्भगम् अदन्तित्वा विवेलिका वृष्यन्दमयोर्जाः सर्वे फलप्रवाध सार्को ओटमरसं विषम् उभाभ्यां प्रहरासि पुच्छेन चास्येन च आस्येन देवलिङ्गिमूते पुच्छधावासत् यदा सदावदातो मे विचक्षुभे यद्या च मानश्चरातो जनाङ्गनु यदात्मनि तन्वो मे विरिष्टं तदा पूर्णद्धृतेन सप्तक्षारन्ता वे मृत्वादे पित्रे पित्राप्यावृतं ऋतानि उभे इदस्योभे अस्य उभे जाते ते उभे अस्य पुष्यतः इंद्र आवरणासुतपाविं सुतं त्वं मद्यं तृतव्रतो युवो रथो ध्वरो देववे एतजे प्रतिस्वसार मुपायातु पीतजे इंद्र आवरण अवधूमत्तमस्वृष्णसोमसवृषणावृषेत्थाम् इदं वामन्दप्रेषिक्तमासद्यास्मिन् बर्हिषि मातयेत्थाम् इंद्र आवरण अवधूमत्तमस्य वृष्णसोमसवृषणावृषेत्थाम् इदं वामन्दप्रेषिक्तमासद्यास्मिन् बर्हिषि मातयेत्थाम् यो नस्य पादशापतो यश्चानस्य पात् सुनेक्षैव विद्युता हत आमूलादनो सुष्यतु ऊर्जं बिभ्रद्वसवनिस्सुमेधाः ओम ऊर्जं बिभ्रद्वसवनिस्सुमेधा अघोरेण चक्षुषा मित्रयेण ग्रहाणो मे सुमनावन्दामानोरमध्वं मा बिभीतमत् इमे गृहामायो ऊर्जस्वन्दपयस्वन्दः पूर्णा वामेन तिष्ठन्तस्तेनो जानन्त्वा यतः
एता मध्येति प्रवसन्त्येतो सोमनसो बहुः गृहानपह्वयामहे नो जानन्त्वातः उपाहूता भूरिधना सखाय स्वातसम्मुतः अक्षध्या आदृश्यास्तग्रहामात्मद्भिभीतनाम् इहेव स्तमानो गातविस्त्वा रूपाणि पुष्यताम् गृहान् उपाकृता भूरिधना सखाय स्वातसम्मुतः अक्षध्या आदृश्यास्तग्रहामात्मद्भिभीतनाम् इहावं सुनृतावन्तः सुभगाम् उपाहूता भूरिधना सखाय स्वातसम्मुतः अक्षुध्या दृश्यास्त गृहामात्मद्भिभीतनाम् उपाहूता इहगाव उपाहूता च अवयाः अधो अन्नस्य कीलाल उपाहूत गृहेषो नः सुनृता आवन्तः सुभगा इरा आवन्तो हसा मुदाः अदृश्या अक्षध्यास्तग्रहामात्मद्भिभीतनाम् इहेव स्तमानो गातविस्त्वा रूपाणि पुष्यताम् ऐष्यामि भद्रेण सा भूजां स्वभवतामया यदज्ञेतपा सा तपया उपतप्यामा हेतपाः या सदस्या भूयात्मा यत्पन्तसु मेधताः अज्ञेतपस्तप्यामः इमा तप्याम हेतपाः सुतानि शृण्वन्तो वयमायुष्पन्तसु मेधताः अयमग्निसत्पादरवृद्धवृष्टोर्धीवा पत्तेन यत्पुरोहितः इदां यत्कृष्णशकुनेरभिनिष्पदन्नभिपदतु आपो मातस्मात् सर्वस्मात् दुरितात्मात् तुम्हतः इदं यत्कृष्णशकुने अवामक्षन्नम् अग्निर्मास्मादेन स्वगानः पच्यप्रपञ्चत् प्रतीचेन फलोहितो रोहितः सर्वान् मत्सपथाधिपरि योयावयायितः यद्दुष्कृतं निच्छमानं यद्वाचेरिव पापया त्वया तद्विस्वतो मुखापा मार्गापावृद्धः स्यावदाता को नखिना बण्डेन यत्स्याः स्माम् अपा मार्गत्वजा वयं सर्वन्तदपः मृद्महे यद्यन्तरिक्ष इति वात आस इति वृक्षेषु गोलापेषु यदस्नावन् प्रजवा उद्यमा आनन्दब्राह्मणं पुनर्मयेत्विन्द्रियं पुनरात्मापुरेण ब्राह्मणं च पुनरग्नयोधिष्ण्यायधास्थामकल्पयन्तां मिहैव सरस्वती व्रतेषु ते दिव्येषु ते विधामासु जुषस्वा हव्यमाहुतमजान्ते विरासुनः इदन्ते हव्यं कृतवत्सरस्वतीदं पितॄणां हविरास्यामृत इमानि उदिता सन्तामानि तेभिर्वजं मधुमन्तस्याम संभावन्दनस्ते अहानि संभावन्दनस्यं रात्रि प्रतिधीयतां मुटानो युच्छतु यत्किञ्चासोमना साहित्या वाचा यज्ञेर्जुहोते हविषायुजोषा तन्मृत्युना निरुणोति संविधानापरा सत्यादाहूतं हन्वस्यां यातु धाना निरुणोति राजरक्षस्य सघ्नतो तेन सत्यम् इन्द्रे एषदा देवा आद्यावसमधन्तु मा तत्संवादसो जुहोति उत्तिष्ठदापापस्तेन्द्रस्य भागमृत्युजम् यदि श्राद्धं जुहोता न यज्ञश्रातं ममत्तानां श्राद्धं हविरोहट्मिन्द्रप्रयाहि जगामसूरो अध्वानो विमध्यं परित्पादते निर्विस्तकाय कलपानवराज पतञ्जरन्दं श्राद्धं मन्यऊधानि श्राद्धमग्नौ स्रोतं मन्ये तदुर्दन्नवीयः माध्यन्दिनेतवानावृष्टानो रेमस्मातु धेहि शान्तापनायितुं निर्मरोदस्तद्दो दुष्टनास्माकोतिरेतः उत्तिष्ठदावापसदेन्द्रस्य भागमृत्युजम् यदि श्राद्धं जुहोता नैद्यश्रातं ममत्तानां श्रातं हविरोहट्मिन्द्रप्रयाहि जगामसो अध्वानो विमध्यं परित्पादते निर्विस्तकाय कलपानवराज पतञ्जरन्दं श्रातं मन्यऊधानि श्राद्धमग्नौ स्मृतं मन्ये नवीयः माध्यन्दिनसमानस दध्रपिबेन्द्रवज्रन्पुरकुज्जोषाणः समिद्धो अग्निर्वरोषणा
सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे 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 सरसिजमुखी सारस नयने सारस नयने सफल मनोरथ साधन शुभदे सरसिजमुखी सारस नयने भवभयभञ्जनी भक्तजनावनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते भुवि परदेवते सुविमल चरिते भुवि परदेवते सुविमल चरिते भुवि परदेवते सुविमल चरिते भुवि परदेवते सुविमल चरिते भवनुत सद्गुणे पाहि नारायणी भुवि परदेवते सुविमल चरिते भवनुत सद्गुणे पाहि नारायणी सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिजमुखी सारस नयने
मानो हे वत्रतो धत्तादाधारत् आयो धर्माणि प्रथमस्य साधतो पुंसे पुरोणि धाश्रयोनं प्रथम आविवेश यो वाचमनोजिताञ्चिकेताम् यस्ते शोका आयतन्वं दिरे चक्षरद्धिरण्यं सुतयो न स्वाहा अत्र आदधेते अमृता आरिणामास्मे वस्त्राणि विष एरायन्ताम् प्रेदेते प्रातरं पूर्व्यङ्गस्तदस्तद आतिष्ठन्त अधुर्यं कविस्सुषस्या मातरा आरिघाटे जां चेधुर्यं पदमेरायेथां तदोषुते महत्प्रोदत्मन्नमः कविः काव्येन कृणामि संयञ्च आवभियन्त आवभिक्षामत्र आमहि रोधाजिक्रे वा वृधेते सप्तमर्यादा कवयस्तदक्षस्तासापिदेका आभभ्यं हरोगात् आयोरहस्कम्भ उपामस्य नीडे पथाम्बे सर्गे धरुणे एषदस्तौ उदामृता सर्वता जेमि कृण्वन्नसूरात्मा तन्वाहस्तत्सुमद्युः उत वा शक्रोरत्नं दधाच्चूर्जया आभा इत्सचातेह विरुद्धाः उत पुत्रपितरं क्षत्रमे एडे ज्येष्ठं मर्यादामह्वयन् स्वस्तजे दर्शन्नता वारुणजास्ते विस्था आवरव्रातदकृणभूपपुंषि अर्धमर्धे नमया सावृणक्षर्धेन सुष्मवर्धते अमुर अविं वृथामजग्मिजं सखा आयं वरोणं पुत्रमदित्या ईशीरं कविशस्तान्यस्मेव पुंसवोचामरोदासि सत्यवाचा तददाथ भवाने सज्येस्थं ततो जज्ञ उग्रस्वेषण्डः सद्यो जज्ञानो निरीणात शत्रुरुण इदे एनं वदन्ति विस्त उमाः वावृधानस्य वासा भूर्यो ओजाश्चत्रुर्धासायाभेसं दधाति अव्यानच्चव्यनच्च सन्ते एनवन्तप्रभृतामदेषु त्वे कृतमपि पृञ्चन्ति भूरिद्वर्यदेते त्रिर्भवञ्चूमाः स्वादस्वादेयस्वादुना सृजा समदस्सु मधु मधूनाभियोधीः यदि चिन्नत्वाधनाजयं दण्डने रणे अनुमदन्ति विप्राः ओजेयस्तुष्मिन् स्थिरमातानुष्वां मात्वा आदभन्तुरेव आसक्तशोकाः ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసులవునికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి
చేడకు మకర రాశి కన్నెపాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పయ్యద చేడకు మకర రాశి కన్నెపాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి గోళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి కోమల పూచి గురుమోవి కోమలికి మేషరాశి ప్రేమ వెంకటపతి గలిసే ప్రియ మిథునపు రాశి పూచి గురుమోవి కోమలికి మేషరాశి ప్రేమ వెంకటపతి గలిసే ప్రియ మిథునపురా ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।